ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ಬಾಧೆಗಳಿಂದ ಮುಕ್ತಿ ಪಡೆಯಲು ಇದು ಉತ್ತಮವಾದ ದಿನ. ಏಕೆಂದರೆ ಇಂದು ಕಾಲಾಷ್ಟಮಿ. ಈ ಕಾಲಾಷ್ಟಮಿಯಂದು ಸೌಭಾಗ್ಯ ಯೋಗವೂ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಕಾಲಚಕ್ರದಿಂದ ಹೊರಗೆ ಇರುವ ಶ್ರೀ ದುರ್ಗಾ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ 108 ಬಾರಿ ಹಾಗೂ ಸಂಜೆ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದರೆ ಸರ್ವ ಬಾಧೆ ತುಂಬಾ ಬೇಗ ಪರಿಹಾರವಾಗುತ್ತದೆ, ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ವೈರಿ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಮಾಡುವ ಕೆಲಸಗಳಲ್ಲಿ ಜಯ ದೊರೆಯುತ್ತದೆ. ಇವತ್ತು ದುರ್ಗಾ ತಾಯಿಯ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ತಾಯಿಯಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಬನ್ನಿ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ, ಶ್ಲೋಕವು ಹೀಗಿದೆ. ಕಾಮೈಸ್ತೈಸ್ತೈರ್ಹೃತಜ್ಞಾನಾಂ ಪ್ರಪದ್ಯಂತೇನ್ಯದೇವತಾಃ ತಂ ತಂ ನಿಯಮಮಾಸಾಯ ಪ್ರಕೃತ್ಯಾ ನಿಯತಾಃ ಸ್ವಯಾ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ. ತಮ್ಮ ತಮ್ಮ ಪ್ರಕೃತಿ ನಿಯಮಾನುರೋಧವಾಗಿ ಬೇರೆ ಬೇರೆ ಕಾಮವಾಸನೆಗಳಿಂದ ಮೋಹಗೊಂಡ ಜನರು ಆಯಾ ನಿಯಮಗಳನ್ನು ಪಾಲಿಸಿ ಬೇರೆ ಬೇರೆ ದೇವತೆಗಳನ್ನು ಭಜಿಸುತ್ತಾರೆ ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ದುರ್ಗಾ ತಾಯಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಸರ್ವಬಾಧಾ ಪ್ರಶಮನಂ ತ್ರೈಲೋಕ್ಯ ಸೌಖಿಲೇಶ್ವರಿ ಏವಮೇವ ತ್ವಯಾ ಕಾರ್ಯಮಸ್ಮದ್ವೈಂ ವಿನಾಶನಂ. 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 सर्वबाधाप्रशमनं त्रैलोक्यसौखिलेश्वरी। एवमेव त्वया कार्यमस्मद्वैं विनाशनम्। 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 सर्वबाधाप्रशमनं त्रैलोक्यसौखिलेश्वरी। एवमेव त्वया कार्यमस्मद्वै विनाशनम्। सर्वबाधा प्रशमनं त्रैलोक्यसौखिलेश्वरी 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 एवमेव त्वया कार्यमस्मद्वै विनाशनम्। सर्वबाधाप्रशमनं त्रैलोक्यसौखिलेश्वरी। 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 एवमेव त्वया कार्यमस्मद्वै विनाशनम्।